यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे संविच्च मे गात्रञ्च मे सूश्च मे प्रसूश्च मे लयश्च भरतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे शयनञ्च मे सुषाश्च मे सुदिनञ्च मे। प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। सेनान्नाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः। कृतकुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलं निधनपतये नमः। निधनरूपाय वै नमो नमः। सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रः सन्महो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। राय प्रचेतसे मेढुषवाय तव्यसे ओचे वसन्तमगुं हृदे सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। ॐ त्र्यम्बकं यजामह इत्याह मृत्योर्मोक्षेयमामृतादिजगावैतदाह उत्किरन्ते भगस्य लेप्सन्ते मोते कृत्वा सजन्ते तथा जनन्दते वशं करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्ते अप्रते क्षमायन्ते अपः परिषञ्चते रुद्रस्यान्तर्हित्ये प्रवा एते एस्माल्लोकाच्यवन्ते एत्र्यम्बकैश्चरन्ते आदित्यञ्चरं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतिष्ठन्ति। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्दत्तमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्त्वत्समारम्भान् मयि यत्तपरो भवेत्। हर हर महादेव।